एकपञ्चाशत् सर्गः विश्वामित्रवृत्तम्। तस्य तद्वचनं श्रुत्वा विश्वामित्रस्य धीमतः हृष्टरोमा महातेजाः शतानन्दो महातपाः। गौतमस्य सुतो ज्येष्ठः तपसा द्योतितप्रभः रामसन्दर्शनादेव परं विस्मयमागतः। सतौ निषण्णौ सम्प्रेक्ष्य सुखासीनौ नृपात्मजौ शतानन्दो मुनिश्रेष्ठं विश्वामित्रमथाब्रवीत्। अपि ते मुनिशार्दूल मम माता यशस्विनी दर्शिता राजपुत्राय तपो दीर्घमुपागता। अपि रामे महातेजाः मम माता यशस्विनी वन्यैरुपाहरत्पूजां पूजार्हे सर्वदेहिनाम्। अपि रामाय कथितं यथावृत्तं पुरातनं मम मातुर्महातेजो दैवेन दुरनुष्ठितम्। अपि कौशिकभद्रं ते गुरुणा मम संगता माता मम मुनिश्रेष्ठ रामसन्दर्शनादितः। अपि मे गुरुणा रामः पूजित कुशिकात्मज इहागतो महातेजाः पूजां प्राप्तो महात्मनः। अपि शान्तेन मनसा गुरुर्मे कुशिकात्मज इहागतेन रामेण प्रयतेनाभिवादितः। तच्छ्रुत्वा वचनं तस्य विश्वामित्रो महामुनिः प्रत्युवाच शतानन्दं वाक्यज्ञो वाक्यकोविदं। नातिक्रान्तं मुनिश्रेष्ठ यत्कर्तव्यं कृतं मया संगता मुनिना पत्नी भार्गवेणे वरेणुका। तच्छ्रुत्वा वचनं तस्य विश्वामित्रस्य धीमतः शतानन्दो महातेजाः रामं वचनमब्रवीत्। स्वागतं ते नरश्रेष्ठ दिष्ट्या प्राप्तोऽसि राघव विश्वामित्रं पुरस्कृत्य महर्षिमपराजितम्। अचिन्त्यकर्मा तपसा ब्रह्मर्षिरतुलप्रभः विश्वामित्रो महातेजाः वेत्स्येनं परमां गतिम्। नास्ति धन्यतरो राम त्वत्तोऽन्यो भुवि कश्चन गोप्ता कुशिकपुत्रस्ते येन तप्तं महत्तपः। श्रूयतां चाभिधास्यामि कौशिकस्य महात्मनः यथा बलं यथा वृत्तं तन्मे निगदतः शृणु। राजासि देशधर्मात्मा दीर्घकालमरिन्दमः धर्मज्ञ कृतविद्यश्च प्रजानां च हिते रतः। प्रजापतिसुतश्चासीत् कुशो नाम महीपतिः कुशस्य पुत्रो बलवान् कुशनाभः सुधार्मिकः। कुशनाभसुतस्त्वासीद् गाधिरित्येव विश्रुतः गाधे पुत्रो महातेजाः विश्वामित्रो महामुनिः। विश्वामित्रो महातेजाः पालयामास मेदिनीं बहुवर्षसहस्राणि राजा राज्यमकारयत्। कदाचित्तु महातेजाः योजयित्वा वरूधिनीम् अक्षौहिणी परिवृतः परिचक्राम मेदिनीम्। नगराणि च राष्ट्राणि सरितश्च तथा गिरीन् आश्रमान् क्रमशो राम विचरन्ना जगामः। वसिष्ठस्याश्रमपदं नानावृक्षसमाकुलम्
नाना मृगगणाकीर्णम् सिद्धचारण सेवितम् देवदानव गंधर्वैः किन्नरैरुपशोभितम् प्रशांत हरिणाकीर्णम् द्विजसंघ निषेवितम् ब्रह्मर्षिगण संकीर्णम् देवर्षिगण सेवितम् तपश्चरण संसिद्धैः अग्निकल्पैर्महात्मभिः अभक्षैर्वायुभक्षैश्च शीर्णपर्णाशनैस्तथा फलमूलाशनैर्दान्तैः जितरोषैर्जितेन्द्रियैः ऋषिभिर्वालखिल्यैश्च जपहोमपरायणैः अन्यैर्वैखानसैश्चैव समन्तादुपशोभितम् वसिष्ठस्याश्रमपदम् ब्रह्मलोकमिवापरम् ददर्श जयतां श्रेष्ठो विश्वामित्रो महाबलः। इत्याशे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये चतुर्विंशतिसहस्रिकायां संहितायां बालकाण्डे विश्वामित्रवृत्तं नाम एकपञ्चाशत् सर्गः।